इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः सागर पोखरेलः। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य पुदुचेर्यां विभिन्नानां विकासपरियोजनानां उद्घाटनं विहितम्। अमुना समाश्वासितं यत् केन्द्रसर्वकारः पुदुचेर्याः विकासाय सर्वतोभावेन साहाय्यं प्रदास्यति इति। केन्द्रीयगृहमन्त्रिणा अमितशाहेन प्रोक्तं यत् आगामिदिवसेष् असमराज्यं पूर्वोत्तरराज्यानि च सकलगृहोत्पादनक्षेत्रे सर्वाधिकयोगदानदायकानि राज्यानि भविष्यन्ति। केषुचित् राज्येष् कोविडसंक्रमणस्य संवर्धितप्रकरणानि निध्याय केन्द्रप्रशासनेन विशिष्टदलानि संगठितानि। भारतपाकिस्तानयोर्मध्ये अद्य नियन्त्रणरेखायां सौहार्दपूर्णस्थितेः निर्माणदिशि समीक्षा संजाता। भारतबंगलादेशयोः मध्ये मार्चमासस्य षड्विंशतितारिकातः मैत्रीपूर्णसम्बद्धनिर्माणदिशि यात्रिणां कृते रेलसेवा समारप्स्यते। अपि च भारत इंग्लैण्डयोः मध्ये क्रीड्यमानायाः चतुःनिकषस्पर्धाश्रृंखलायाः तृतीयनिकषस्पर्धायां भारतेन भद्रतरं प्रदर्शनं कृतम्। कोरोना महामारीं विरुध्य संघर्षे राष्ट्रः ऐक्यभावनया युध्यते। भवन्तोऽपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखावरकं सन्धारयन्तु। सामाजिकदौर्यं परिपालयन्तु। पाणिपादं च यथासमयं प्रक्षालयन्तु। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य पुदुचेर्यां विभिन्नानां विकासपरियोजनानां उद्घाटनं विहितम्। अमुना समाश्वासितं यत् केन्द्रसर्वकारः पुदुचेर्याः विकासाय सर्वतोभावेन साहाय्यं प्रदास्यति इति। प्रधानमन्त्रिणा एतत् वक्तव्यम् अद्य पुदुचेर्यां 30 अर्बमूल्याधिकानां नैकासां कल्याणकारी परियोजनानां अनावरणस्य शिलान्यासस्य च अनन्तरं कार्यक्रमं सम्बोधयता प्रतिपादितम्। केन्द्रीयमन्त्रिणा अमितशाहेन प्रोक्तं यत् आगामिदिवसेष् असमराज्यं पूर्वोत्तरराज्यानि च सकलगृहोत्पादनक्षेत्रे सर्वाधिकयोगदानदायकानि राज्यानि भविष्यन्ति। अमुना धार्मिकसमारोहे उपस्थितेः परं जनसमूहं सम्बोधयता एतदपि उक्तं यत् असमराज्यं जलाप्लवरहितं हिंसायुक्तं लुण्ठनादिप्रकरणैः मुक्तं च भवेत् इति सबलं प्रतिपादितम्। प्रोक्तं यत् अमुना असमराज्यं समग्रविकासस्य पथि वर्तते। अपि च कदाचित् एतत् हिंसायाः विरोधस्य प्रतिमूर्तिः आसीत्, परम् अद्य विकासमार्गे सर्वदा उत्तमव्यवस्थायुक्तराज्यत्वेन प्रसिद्धमस्ति। केषुचित् राज्येष् कोविडसंक्रमणस्य संवर्धितप्रकरणानि निध्याय केन्द्रप्रशासनेन विशेषदलानि संगठितानि। एतैः दलैः संक्रमणसंवर्धितराज्येष् यात्रां विधास्यते। संक्रमणस्य संवर्धितप्रकरणविषये च समीक्षा विधास्यते। कारणानि च समीक्षन्ते। एतानि राज्यानि सन्ति महाराष्ट्रः, केरलः, कर्णाटकः, तमिलनाडुः, पश्चिमबंगालः, छत्तीसगढ़ः, पंजाबः, मध्यप्रदेशः, जम्मूकश्मीरः, गुजरातश्च। केन्द्रीयस्वास्थ्यमन्त्रालयानुसारि सम्प्रति महाराष्ट्रः प्रथमं स्थानं संधत्ते, यत्र दैनिकानुसारं सर्वाधिकप्रकरणानि सम्प्राप्तानि सन्ति। महाराष्ट्रे प्रतिदिनं प्रायः 8,000 प्रकरणानि सम्प्राप्यन्ते। एवञ्च तदनन्तरं केरलप्रदेशे प्रायः 4,000 प्रकरणानि, पंजाबे च 600 प्रकरणानि प्राप्यन्ते। भारतपाकिस्तानयोः मध्ये अद्य नियन्त्रणरेखायां सौहार्दपूर्णस्थितेः निर्माणदिशि समीक्षा संजाता। रक्षामन्त्रालयेन प्रोक्तं यत् उभयोः देशयोः सैन्यप्रमुखयोः मध्ये नियन्त्रणरेखा विषयिकी स्थितिम् अधिकृत्य मन्त्रणा संजाता। एवञ्च मन्त्रणायां नियन्त्रणरेखोपरि शान्ति सौहार्दपूर्णस्थिति निर्माणदिशि नैके विषयाः चर्चिताः।
भारतसैन्यप्रमुखयोः मध्ये विहितवार्तायाम् एतत् पूर्णरूपेण स्पष्टीकृतं यत् सम्प्रति उभाभ्यां देशाभ्यां नियन्त्रणरेखायाः उल्लङ्घनं न स्यात् तथा च न कस्यापि प्रकारस्य गोलिकाप्रहारकार्यान्वयनं भवेत्। उभयोः देशयोः ध्वजमेलनोपवेशनविषये अपि सहमतिः जाता। भारतबंगलादेशयोः मध्ये मार्चमासस्य 26 तारिकातः मैत्रीपूर्णसम्बन्धनिर्माणदिशि यात्रिणां कृते रेलसेवा समारप्स्यते। भारतबांग्लादेशयोः रेलयानविभाग अधिकारिणां मध्ये एतत् विषयम् उपलक्ष्य द्विदिवसीया बृहन्मन्त्रणा सञ्जाता। तच्चान्तरा कटिहारक्षेत्रीय रेलसेवाप्रबन्धकेन रवीन्द्रवर्मणा संसूचितं यत् नूतनरेलसेवा पश्चिमबंगालस्य जलपाईगुरी एवञ्च बांग्लादेशस्य ढाकाक्षेत्रपर्यन्तं प्रचलिष्यति। मन्त्रणायाम् अस्यां बंग्लादेशस्य रेलप्रबन्धकः शाहिदुल इस्लाम, रेलवेप्रबन्धकः सेलदाह शैलेन्द्रसिंहश्चापि उपस्थिताः आसन्। नूतनरेलयानं साप्ताहिकीरूपेण सोमवासरे, गुरुवासरे च जलपाईगुरीतः एवमेव शुक्रवासरे ढाकातः प्रचलिष्यति। वाणिज्य उद्योगमन्त्रिणा पीयूषगोयलेन प्रोक्तं यत् भारतं समीचीनरीत्या कोरोना महामार्याः उन्मूलनस्य पथि अस्ति, अपि च औषधोपक्रमोद्योगाः अपि अस्मिन् दिशि अग्रेसराः वर्तन्ते। एतत् सम्बद्धं षष्ठमे अन्ताराष्ट्रियसम्मेलने अमुना औषधोपक्रमक्षेत्रसम्बद्धा जनेभ्यः महामारीम् अवसररूपेण परिवर्तयितुम् आग्रहः कृतः। अत्रावसरे एतदपि भणितं यत् भारतं विगतवर्षेषु स्वास्थ्यपर्यवेक्षणक्षेत्रे विशेषध्यानाकर्षणं प्रदर्शयता दृढस्थितौ वर्तते। संस्कृतवार्तायाः संस्करणमिदं आकाशवाणीतः प्रसार्यते। केन्द्रप्रशासनेन निवेशकाः परामृष्टाः यत् निधि व्यावसायिकोपक्रमेषु निवेशात् पूर्वं तत्सम्बद्धनिर्देशाः नियमोपनियमाश्च पूर्णतया निरीक्षणीयाः सत्यापितव्याश्च। केन्द्रीयमन्त्रालयेन अद्य एतत् सम्बद्धात्मिकीं परामर्शरूपरेखा प्रस्तुता एवञ्च निवेशकाः निर्दिष्टाः यत् यदा निवेशकः निधिनिवेशोपक्रमेषु निवेशं करोति तत्पूर्वं सर्वै नियमावली च निरीक्षणीयाः, यतोहि साम्प्रतं यावत् एतादृशानि नैकानि प्रकरणानि प्राप्तानि यत्र निवेशकः स्वमूल्यनिधिं पूर्णरूपेण प्राप्तुं न शक्नोत्, पूर्णनियमज्ञानाभावे तस्य राशिः पूर्णरूपेण न सुरक्षिता इति सूचना प्रदत्ता। केन्द्रसर्वकारेण अद्य द टॉप ऑनलाइन स्ट्रीम इत्यस्य अपि च सामाजिकसञ्जालपटलाय दिशानिर्देशाः सामाजिकपटल आचारसंहितायाः उद्घोषणा कृता। नवदिल्ल्यां संचारप्रौद्योगिकमन्त्रिणा रविशंकरप्रसादेन वार्ताहरान् प्रबोधयता उक्तं यत् दिशानिर्देशेषु सामाजिकसञ्जालक्षेत्रस्थ सम्भ्रमाणां समनार्थम् अनुपालन अधिकारी इत्यस्य नियुक्तिः भवेत्। अवधेयमस्ति यत् दिशानिर्देशाः सामाजिकसञ्जालेषु आपत्तिजनकसामग्रीणाम् आधिक्यकारणात् तस्य शमनार्थं प्रदत्ताः। भाजपा इति दलस्य राष्ट्रिय अध्यक्षेण जेपी नड्डावर्येण कोलकातायां दलस्य सम्मर्द श्रोताभियानस्य लोखो सोनार बंगला इति नामना प्रारम्भो विहितः। देशे साम्प्रतं यावत् 170,000 उत्तर 26,00,000-अधिकेभ्यः जनेभ्यः सूच्यौषधानि प्रदत्तानि। स्वास्थ्यकल्याणमन्त्रालयेन विज्ञापितं यत् 24 होरासु 47,900-3,00,000-5,00,000 जनेभ्यः सूच्यौषधानि प्रदत्तानि। भारत इंग्लैण्डयोः मध्ये क्रीड्यमानायाः चतुर्निकषस्पर्धा श्रृंखलायाः तृतीयनिकषस्पर्धायां भारतेन भद्रतरं प्रदर्शनं कृतम्। इंग्लैण्डदलस्य प्रथमपर्याये 12 धावनांकानां प्रत्युत्तरे भारतस्य प्रथमपर्यायः 45 उत्तरैकशत